11 मुखी हनुमान जी का यह धनदायक मंत्र एक बार सुनकर देख लें भक्तों। आपके पास इतना करोड़ का धन दौलत आएगा कि आप गिन नहीं पाओगे, क्योंकि यह धनदायक मंत्र हनुमान जी के उस कृपालु रूप का आवाहन करता है जिनके 11 मुखों से करोड़ों कुबेरों की ऊर्जा निकलती है। यह वही एकादश मुखी स्वरूप हैं जिन्हें देवता गण भी धन और सौभाग्य के लिए स्मरण करते हैं। जब कोई भक्त इस मंत्र का जाप पाठ करते हैं या मंत्र उच्चारण पाठ को श्रवण करते हैं तो उनके जीवन से दरिद्रता उसी पल नष्ट होने लगती है और करोड़ों की समृद्धि उसके पास आने लगती है। अगर आप बार बार कर्ज में फंसते हैं, लाख कोशिशों के बाद भी पैसा आपके पास नहीं टिकता है या भाग्य आपका साथ नहीं देता है, तो यह मंत्र आपके जीवन का सबसे बड़ा बदलाव बन सकता है भक्तों। बस आप 11 मुखी हनुमान जी का स्मरण करते हुए इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार श्रवण करें। हनुमान जी आपकी सभी परेशानियों को खत्म करके आपकी सभी मनोकामनाओं की पूर्ति करना प्रारंभ कर देंगे भक्तों। सच्चे मन से पूरा श्रवण करें और अपने सपनों को पूरा करें। एकादश वदनः सक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन संपदाम्। ओम ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटि धन प्रदाय स्वाहा। एकादश वदनः सक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन संपदाम्। ओम ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटि धन प्रदाय स्वाहा। एकादश वदनः सक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन संपदाम्। ओम ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटि धन प्रदाय स्वाहा। एकादश वदनः सक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन संपदाम्। ओम ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटि धन प्रदाय स्वाहा। एकादश वदनः सक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन संपदाम्। ओम ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटि धन प्रदाय स्वाहा। एकादश वदनः सक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन संपदाम्। ओम ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटि धन प्रदाय स्वाहा। एकादश वदनः सक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन संपदाम्। ओम ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटि धन प्रदाय स्वाहा। एकादश वदनः सक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन संपदाम्। ओम
ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादश वदनाय कोटिधन प्रदाय स्वाहा। एकादश वदनः शक्तः रत्नकुण्डलमण्डितः सिंहनाद प्रभावी च दारिद्र्य विनाशकः सुवर्णकाय सम्पन्नः भक्त सौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धन सम्पदाम्। ॐ
ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ ह्रीं श्रीं हं हनुमते एकादशवदनाय कोटिधनप्रदाय स्वाहा। एकादशवदनः सक्तः रत्नकुण्डलमण्डितः सिंहनादप्रभावी च दारिद्र्यविनाशकः सुवर्णकाय सम्पन्नः भक्तसौभाग्यवर्धकः स्मरेण तु यस्यैव लभते धनसम्पदाम्। ॐ
ह्रीं श्रीं हम हनुमते एकादश वदनाय कोटि धन प्रदाय स्वाहा। अगर आप चाहते हैं कि हनुमान जी की कृपा आपके ऊपर हमेशा बनी रहे तो आप सही कर्म करते रहें और चिंता से मुक्त होकर इस मंत्र पाठ को 11 या 108 दिन तक नित्य दिन एक बार जरूर सुनें। मंत्र को लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी को जरूर बजाएं। धैर्य रखें, हनुमान जी आपकी सभी मनोकामनाओं की पूर्ति बहुत जल्द करेंगे भक्तों।